Namaste to one and all present here. India is the birthplace of great civilizations, epics, and eminent playwrights who have spun yarns for the posterity to relish and learn. One amongst the most revered playwright is Mahakavi Bhasa. Bhasa was one of the most celebrated and prominent playwright of Indian Sanskrit literature, predating Kalidasa. Most of his plays were lost for centuries, only until it was rediscovered in the early 20th century by T. Ganapati Shastri, who found 13 Sanskrit plays, some of them being Charudatta, Balacharita, Pratigna, and many more. Pratima Nataka of Bhasa is the only Sanskrit play which sees the good in all characters. Probably, Bhasa would have emulated the thought of Prahlada in his stuti to Narsimha, who says, Sanjodidastad akhilam bhagavat swarupam, where he sees every character as virtuous replicas of God. Bhasa here has a soft corner for Kaikeyi, who is a famous bad character in the classic of Ramayana. He thinks that every character is as simple linchpins in the scheme of play of God. Pratima Nataka gets his name from the scene of action of Hall of Statues. Bharata gets into the hall to see statues of his forefathers and is shocked to see his father's statue and then learns about his death. He later learns from one of his attendants that his mother Kaikeyi was responsible for his demise and his elder brother's exile. Indian performers from Qatar have come together to organize a platform called Natya Dharmi under Samanvayam, which mainly focuses on preserving India's rich culture, heritage, and literature. Natya Dharmi presents to you Pratima Nataka under the able direction of M.P. Radhakrishnan. So, dear friends and audience members, sit back, enjoy, and get mesmerized in Mahakavi Bhasa's Bharat. सुग्रीव
इदानीं नाटकस्य अस्य शुभारम्भं करिष्यामि। पश्यामि। भवतु विज्ञातम्। इदानीं भूमिपालेन कृतकृत्यां कृता प्रजारामाभिधानं मेदन्यां शशाङ्कमभिषिञ्चिताम्। दशरथ महाराजा आज्ञापयति शीघ्रं भर्तृदारकस्य रामस्य अभिषेकसंभाराः आनीयन्ताम् इति। यत् आज्ञप्तं महाराजेन तत् सर्वं संकल्पितं। पश्य छत्रं छत्रं सौव्यजनं सनन्ति पटहं भद्रासनं कल्पितं न्यस्ता हेममय सदर्भकुसुमा तीर्थाम्बुपूर्णा खडा। इत्येवं शोभनं कृतम्। आर्या सम्भावका सङ्गीतशालां गत्वा नाटकीयानां विज्ञापय। कालोचितेन नाटकेन सज्जा भवता इति।
निमित्तं खलु मया एतदानीतम्। उन्मतिके एवं दोषो वर्तते। गच्छ, निर्यादय निर्यादय, अथवा तिष्ठ। किं नु खलु ममापि तावत् शोभते। तव खलु शोभते नाम सौवर्णमिव वर्कलं समृद्धम्। एवं मया श्रुतं भद्रतारकम् अभिषिच्य महाराजा धनं गमिष्यतीति। यदि एवं न सा अभिषेक उदकं गोदकं नाम मैथिली किमिदं कथ्यते? न खलु किञ्चित् इयं दारिका पठति अभिषेकः अभिषेकः इति। अवगच्छामि ते कुतूहले। अस्ति अभिषेकः, श्रूयताम्। शत्रुघ्न लक्ष्मण गृहीत घटेऽभिषेके छत्रमु स्वयं प्रपतिना रुदित गृहीते सम्प्रामया किमपि मन्थरया जगन् सम्प्रा
भूपते तव प्रियवल्लभ भूपते तव प्रियवल्लभ कैकेयी मतमिमं शृणु कैकेयी मतमिमं शृणु भवे भरतो राजा भवे भरतो राजा रामो वसतु कानने रामो वसतु कानने राज्ञशनैरभिहिते च न च अस्मि राजा न चास्मि राजा प्रियं मे प्रियं महाराजेव महाराजा आर्यपुत्रेव आर्यपुत्र मैथिली किमर्थं विमुक्तालङ्कारासि वत्कलानीव किम् एते सूर्यरश्मयः किमिदम् इक्ष्वाकूणां वृद्धालङ्कारः त्वया धारिते अस्ति अस्माकं प्रीति आनय कथं कथं मोहमुपगतयति यदि न सहसे राज्ञो मोहं तनुः स्पृशः मा दया अक्षोभ्यक्षोभितकेन लक्ष्मणो धैर्यसागर येन रुष्टेन पश्यामि शताकीर्णं विवग्रतः कथं कथं मोहमुपगतयति यदि न सहसे राज्ञो मोहं तनुः स्पृशः मा दया सुमित्रात्मज किमिदं कथं कथं किमिदं भरतो वा भवेत् राजा वयं वा ननु तत्समम् यदि ते अस्ति धनुश्लाखा स राजा परिपाल्यताम् न शक्नोमि रोषं धारयितुं भवतु गच्छामः तावत् वत्स लक्ष्मण इतस्तावत् आर्य अयमस्मि तादे धनुर्नमयि सत्यमवेक्षमाने मुज्जानी मातरी शरं सुदनं हरन्तया दोषेषु बाह्यं अनुजं भरतं हनानि किं रोषणाय रुजिरं त्रिषु पादकेषु आदिक् अस्मान् अविज्ञाय उपालम्बसे यत्कृते महदि क्लेशे राज्ये मे न मनोरथः वर्षाणि किल वस्तव्यं 14 वने त्वया भो कष्टं 14 वर्षाणि वने वस्तव्यम् इति श्रुत्वा मोहमुपगता अस्माकं पिता मैथिली मङ्गलार्थे अवदादिके दत्तान् तावत् वत्कलानानय अन्ये नृपैः न वाप्तं न उपपादितं धर्मम् इदानीम् अहं करोमि गृह्णातु आर्य मैथिली किं व्यवसितं ननु सहधर्मचारिणी खलु अहम् गुरोर्मे पादशुश्रूषां त्वमेव कर्तुमिच्छसि तवेव दक्षिणपादो मम सव्यो भविष्यति दीयतां खलु आर्यपुत्र सन्तप्यते सौमित्री तपस्सङ्ग्रामकवचं नियमद्विरताङ्कुश खलु येनम् इन्द्रियश्वाना गृह्यतां धर्मसारथी गृह्यतां धर्मसारथी गृह्यतां धर्मसारथी
अनर्हतः अनशोभाजनं लोके परित्यक्तः त्वराभ्यः पुत्र राम वत्स लक्ष्मण वधु वैदेही मे प्रतिवचनम् पुत्रका शून्यमिदम्बो खलु तत्र भवान् सुमन्त्रः प्राप्तः। अपि रामेण सह सुमन्त्रः प्राप्तः? न खलु रथेन सह सुमन्त्रः प्राप्तः। महाराज समाशुषि समाशुषि सुमन्त्र एक एव ननु प्राप्तः। महाराज शून्यरथेन तत्र भवान् सुमन्त्रः प्राप्तः। शून्य प्राप्तो यदि रथो भग्नो मम मनोरथः। नूनं दशरथं नेतुं कालेन प्रेषयितो रथः। शीघ्रं प्रवेशयताम्। यदाज्ञापयति महाराज। किमु वक्तव्यं किमु वक्तव्यं पुत्रवियोगार्थं तबन्धं राजानं किमु वक्तव्यं। जयतु जयतु महाराज। कुमे राम को लक्ष्मण को पुत्रवधू वैदेही शृंगिवेरपुरे रथावधीर्य अयोध्याभिमुखां स्थित्वा सर्व एव महाराजं शिरसा प्रणम्य बाष्पस्तंभित खण्डत्वात् हनुक्त्वा एव वनं गताः। कथं हनुक्त्वा एव वनं गताः? रामगात्रस्पर्शनेन परिभूतेन गात्रेण परिषयसु मां गाढम् आलिङ्गनं कुरु। उचितां कैकेय्याः क्षिप्रमाणि यदा पुत्र भरत पापं सफलमस्तु इति। यदाज्ञापयति महाराज। रामकथा श्रवण संदग्ध आश्वासयितुम् आगताः
वयं विश्वविजयी मत्पितामहो रघु अत्र भवान् मे पिता अजः किमभिगमनकारणं भवद्भिः सह वसने समयो ममापि तत्र रामा वंशलक्ष्मण वधुवैदेही अहं पितॄणां सखाकाशं गच्छामि पितरः अहमपि आगच्छामि हा हा महाराजा हा हा महाराजा अहं देवकलिकः प्रतिमागृहस्यास्य रक्षाकरः भवतु इदानीं कृतम् अत्र आदराजभटेन आज्ञाप्तं कार्यम् यावत् मुहूर्तं तया सह प्रिये चारुशीले प्रिये चारुशीले। अरे दास्यपुत्र किमिदानीं कर्म न करोषि? ताडयम ताडयम ताडिदेतुं क्यों करिष्यसि? अधन्यस्य मम कार्तवीर्यस्य इव बाहुसहस्रं नास्ति। बाहुसहस्रं? बाहुसहस्रेण किं कार्यं? बाहुसहस्रेण त्वं हनिष्यामि। एहि दास्यपुत्र मृते मोक्ष्यामि। शक्यमिदानीं भर्ता मे अपराधं ज्ञातुं नास्ति किल? अपराधो नास्ति? ननु मया सन्दिष्टः स्वर्गङ्गदस्य राजा दशरथस्य प्रतिमागेहं दृष्टम्। अद्य कौसल्या पुरोगैः सर्वैः अन्तपुरैः इह आगन्तव्यमिदम्। अत्र इदानीं त्वया किं कृतम्? पश्यतु भर्ता सौधवर्णकदत्त चन्दन पञ्चाङ्गुल भित्तयः अवसक्तमालधाम शोभिनी द्वाराणि प्रकीर्णाः वालुगः। वद अत्र इदानीं मया किं न कृतम्? ओ उत्तमम्। यद्येवं त्वम् अन्तगच्छ। यावद् अहमपि सर्वं कृतमिति अमर्त्याय निवेदयामि।
प्रदेशे विश्रमिष्ये। भवतु दृष्टम् एतस्मिन् वृक्षान्तराविष्कृते देवगृहे मुहूर्तं विश्रमिष्ये। भो सूत एकान्ते विश्रामय अश्वान्। चंदन पंचांगुलो भित्तयः प्रगयना वालुका किं नु खलु पार्वणोऽयं विशेषः अथवा कस्य नु खलु देवतस्य स्थानं भविष्यति। बहु मामैव न खलु प्रणामकार्यः क्षत्रियाः हि अत्र भवन्तः। एवं क्षत्रियाः हि अत्र भवन्तः। के नाम अत्र भवन्तः? इक्ष्वाकवः। इक्ष्वाकवः इति एते ते अयोध्याभर्तारः। अभिधीयताम् कः तावत् अत्र भवान्? अयं विश्वजितो यज्ञस्य प्रवर्तयिता धर्मप्रदीपो दिलीपः। नमस्तुते धर्मपरायणाय दिलीपाय। अभिधीयताम् कः तावत् अत्र भवान्? अयं खलु तावत् पुण्याः शब्दरवो रघुः। अहो बलवान् मृत्युः। अभिधीयताम् कस्तावत् अत्र भवान्? अयं खलु तावत् प्रिया वियोग निर्वेद परित्यक्त राजभारो अजः। नमस्तुते श्लाघनीय पश्चात्तापाय। येन प्राणाश्च राजं च स्त्रीशुल्कार्थे विसर्जितः इमां दशरथस्य प्रतिमां त्वं किं न पृच्छसे? दादा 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 हृदय भव सकामं यत्कृते शृणु पितृनिधनं च ते गच्छ धैर्यं च तावत्। आर्य आर्य हार्येदि हार्येदि इक्ष्वाकुकुलालाभः खलु अयं। कश्चित् कैकेयीपुत्रो भरतो भवन्ननु। हत किं दशरथपुत्रो भरतोऽस्मि न कैकेय्या। नमो नमः श्री आर्यं भरतम् अयोध्या भर्तारम्। भर्ता अनुज्ञां देहि गन्तुम्। तिष्ठ शेषम् अभिधीयताम्। कः गतिः श्रूयताम्। निर्यातः तत्र भवान् दशरथः सीतालक्ष्मणसहायस्य रामस्य वनगमन कारणं
अहं न जाने। कथं कथं आर्यः अपि वनं गतः। दादा आर्य दादा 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 कुमार समाशुषि कुमार समाशुषि। उत्सरद आर्य उत्सरद प्रतिमा गृह दर्शनार्थं देव्य आगता। अये काले खलु आगतां देव्यः पुत्रे मोहमुपगते हस्तस्पर्शो हि मातॄणां अचलस्य जलाञ्जलिः। इदो भवत्यः हन्द पश्य इदं प्रतिमारूपी महाराजस्य वासस्थान। अयं हि पतितः कोऽपि वयस्थ इव पार्थिवः परसङ्गाम् अलङ्कर्तुं गृह्यतां भरतोऽह्ययम्। आर्य को भवान्? जेदु जेदु महाराज पुत्र भरत सुमंद्रोस्मि। दादा दादा अदा मातॄणाम् इदानीं का अवस्था? एषा न अवस्था। मम मातुश्च मध्यस्था त्वं न शोभसे। गंगा यमुनयोर्मध्ये कुनतीव प्रवेशितः। जादा मम पुत्र भरत किं मया कृतं? किं कृतमिति वदसि? जादा किं न वन्दसे मातरम्? अम्बा त्वमेव मम माता। जादा महाराजस्य सत्यवचनं रक्षन्त्या मया तथोक्तं। किमिति किमिति? पुत्रगो मे राजा भवतु इति। पत्कले हृदराजस्य पदादि सह भार्यया वनवासं त्वया अत्यप्तम्। सर्वं वृत्तान्तं देशकाले निवेदयामि। कुमार येदो वसिष्ठ वामदेवो तत्र भवतः अभिषेकं पुरस्कृत्य इह आगतवन्तौ। अनुगच्छन्तु पौरजनाः। अभिषेकं विसर्ज्य को भवान् यास्यति? अभिषेकमिति इह अत्र भवत्यै प्रदीयताम्। को भवान् यास्यति? तत्र यास्यामि यत्रासो वर्तते लक्ष्मणप्रियः। न अयोध्या तं विना अयोध्या सा अयोध्या यत्र राघवः। भो सूत रथं आनय। यत्रास्ति श्री रामचंद्र सन्निधिः नियता मे रथो
तत्र दर्शनं मे भविष्यति। कृतज्ञश्च प्राकृत प्रिय साहसः भक्तिमान् आगतः कश्चित् कथं तिष्ठतु ह्यातिथिः इक्ष्वाकुमार स्वस्ति आयुष्मान् भव। तादा नरपति निधनं भवत् प्रवासं भरत विषादम् अनाददां कुलस्य बहुविधम् अनुभूय दुष्प्रसह्य गुणैव बहु अपराधम् आयुषा मे। तादा तादा युदन्तं मारिपुत्रं पुनः विरोधयति दादा। प्रसीदतु आर्य। अहं भवच्चरणम् आश्रित्य अत्र जनस्थानेव निवसिष्यामि। इह स्थास्यामि देहेन, तत्र स्थास्यामि कर्मणा। नाम्नैव भवतः राज्यं कृतरक्षं भविष्यति। मैवं नृपं स्वसुकृतेः अनियातसिद्धिं वैश्याभितो न परिरक्ष्यसि चेत् स्वराज्यं। हन्ता अनुत्तरम् अभिहितम्। समयतः ते राज्यं परिपालयामि। वत्स, कः समयः? मम हस्ते निक्षिप्तं तव राज्यं 14 वर्षान्ते प्रतिगृहीतुम् इच्छामि। तदास्तु आर्य, अन्यमपि वरं हर्तुमिच्छामि। वत्स, किमिच्छसि? किमहं ददामि? किमहम् अनिष्टास्यामि? Yeah.
किञ्चित् मयार्जितम् अचिरेणेव कालेन भरतेन अद्य सञ्चितम् वत्स भरत एवमस्तु स्वागतम् अतिथे अयि भगवन् अभिवादि साधु विशेषितं खलु रूपं स्वरेण ओ स्वस्त्यस्तु ते स्वस्तिः काश्यप गोत्रोऽस्मि सांगो वांगम वेदमदीये मानवीयं धर्मशास्त्रं माहेश्वरं योगशास्त्रं बार्हस्पत्यम् अर्थशास्त्रं वेदादिदेः न्यायशास्त्रं प्राचेतसं श्राद्धकल्पं च श्राद्धकल्पमिति सर्वाः श्रुतीः अधिक्रम्य श्राद्धकल्पे स्पृहा दर्शिता किमेतत् भगवन् श्वः तत्र भवत तादस्य अनुसंवत्सर श्राद्धविधि श्राद्धक्रियाकाले केन पितृं तर्पयामि सर्वं श्रद्धया दत्तं श्राद्धं श्रूयता विरूढेषु दर्भाः औषधीषु तिलाः कलायां शाकेषु पशुषु गौः खड्गो वा
भगवन् भाशब्देन अन्यदपि अस्ति इति अवगतम्? अस्ति अस्ति प्रभावसम्पाद्यम्। भगवन् एष एव मे निश्चयः। उभयस्यास्ति सान्निध्यम्। एतत् साधयिष्यति। धनुर्वा तपसि श्रान्ते, श्रान्ते धनुषि वा तव। सन्ति सन्ति हिमवति प्रतिवसन्ति। सन्ति हिमवत सप्तमे शृङ्गे। सन्ति शिवशिरपतित गङ्गाम्बुपायिन। सन्ति वैढूर्य श्यामपृष्ठा पवन समजवा। सन्ति काञ्चन पार्श्वो नाम मृगा। तैर्महर्षय श्राद्धान् अभिवर्धयन्ति। तैर्तर्पिता सुतफलं पितरो लभन्ते। मैथिली गच्छाम्यहम्। न गन्तव्यम्। मैथिली गच्छाम्यहम्। न गन्तव्यम्। हिमवद्गिरिकाननेषु सुवर्णवर्णं हरिणं गृहीतुं गच्छाम्यहम्। न गन्तव्यम्। न गन्तव्यम्। तावसवचनं सत्यं भविष्यति। तादस्य श्राद्धविधि च अनुष्ठातव्यम्। यदारिपुत्र आज्ञापयति। अये विद्युत् संवाद इव दृश्यते। हो दाशरथे गृहस्थमेव भवन्तं पूजयति हिमवान्। एषः एषः काञ्चन पार्श्वः। एषः आर्यपुत्रस्य विजयः। अर्हत्येष हि पूजाय। लक्ष्मणं ब्रूहि मैथिली। आर्यपुत्र ननु तीर्थयात्रातः उपावर्तमानं कुलपतिं प्रत्युत्गच्छेति सन्तुष्टः सौमित्रे। तेन हि अहमेव यास्यामि। अहो बलम्, अहो वीर्यम्, अहो सत्त्वम्, अहो जवः। राम इत्यक्षरैः अल्पैः स्थाने व्याप्तमिदं जगत्। आर्यपुत्र विरहितया भयं मे अत्र उत्पद्यते। मायया अपहृते रामे सीतामेकां तपोवना। हरामि रुदतीं बालां। हरामि रुदतीं बालां। अमन्त्रोक्तमिव आहुतिं।
द्रौपदिनो जटायुः अन्तरिक्षे प्रवर्तम् युद्धम् एषः रावणः एषः जटायुः संकृतेन रावणेन हसिना आदिक् कदिनो अत्र भवान् जटायुः स्वर्गोऽयमस्तु स्वर्गोऽयमस्तु आगम्यता इमं वृत्तान्तं तत्र भवते राघवाय निवेदिष्यावः यथा अहं भोः त्वमप्येव पुत्रशोकाल्पभिषसे संचारी देव शृणु मम शोकं सूर्य शापफलदुःखान् विजया मन्त्रते रामस्य सकाशात् सुमन्त्रः आगतः इति कः विशेषः? कः विशेषः इति श्रूयतां विशेषः। यः स्वराज्यं परित्यज्य त्वन्नियोगात् वनं गतः तस्य भार्या हृदा सीता अपर्याप्ते ते मनोरथः कष्टं
अस्तो महाराजः। सुमन्द्र आचक्षः विस्तरेण। राज्ञापयति भवति। कुमार श्रूयता पुरा मृग्याङ्गदेन महाराजेन शब्दशरेण मुनितनयो हिंसिता। भो राजन् त्वमपि पुत्रशोकात् विवस्यते इति मुनि शशाप। दृष्ट्या अनपराधात्र भवति। अम्ब यत् भ्रातृस्नेहात् समुत्पन्नमनसा मया दूषितात्र भवति तत् सर्वं मर्ष्येतव्यम्। अम्ब अभिवदे। का नाम मातापुत्रकस्य अपराधं न मर्शयति। उत्तिष्ठ उत्तिष्ठ, कोऽत्र दोषः? अनुगृहीतोऽस्मि। अद्यैव अयम् आर्यस्य रामस्य सहायार्थं कृष्णं राजमण्डलम् उद्योजयामि। बलैः सखीति सीते सखीति सीते च जानकीति यथा मय स्निग्धतरं स्नुषेति तपस्विदारै
समुदित बलवीर्यं रावण नाशयित्वा जगति गुणसमग्र प्राप्य सीता विशुद्धा वचनमपि गुरुणा अन्दश पूरयित्वा मुनिजनवनवासं प्राप्तवान् अस्मि अधिगत नृपशब्दम् धार्यमाणादपत्रम् विकसितकृतमौलिं तीर्थत्वायाभिषिक्तम् गुरुमधिगतलीलं वन्द्यमानं जनौखैः नवशशिनमिवार्यं पश्यतो मे न तृप्ति
पर्यन्ताम् इमां सागरपर्यन्ताम् हिमवत् विन्ध्यकुण्डलाम् हिमवत् विन्ध्यकुण्डलाम् इमां सागरपर्यन्ताम् इमां सागरपर्यन्ताम् महीम् एकातपत्राङ्गाम् महीम् एकातपत्राङ्गाम् राजसिंह प्रशास्तु न राजसिंह प्रशास्तु न राजसिंह प्रशास्तु न राजसिंह प्रशास्तु न इमां सागरपर्यन्ताम् इमां सागरपर्यन्ताम् इमां सागरपर्यन्ताम्. Let me take this opportunity to introduce the cast and crew of Pratika Natakam. Sutradhara and Tapasa 1 by Suresh. Dasharatha by Premchand. Sri Rama Vaishnav R. Bharata by Kiran Raj. Maithili by Arundhati. Lakshman and the instrument Chenda by Ajish. Shatrughna, Jatayu and Suta by Ranjit. Ravana and Devakalika by Shibu. Tapasa Ravana by Harinarayan. Sumantra by Durga Prasad. Avadhatika and Kanchana Parasha by Smriti Haridas. Kausalya, Pratihari and Mother of Shravana by Mini. Kaikeyi and Nati by Shija Unikrishnan. Tapasa 2 by Srijit. Janasthanavasi by Dev Kumar Verma. Music by Arjun Raj. Art by Gayatri Haridas and Bindu Haridas. Makeup by Gayatri Haridas, Smita Gopi Krishnan, Sulekha Radhakrishnan and Bindu Haridas. And the play directed by MP Radhakrishnan. I would also take this opportunity to thank everyone who helped us put this play together, the sound and control system, and this wonderful audience. Thank you and namaste. No words. एवं संस्कृतेन अभिनयः कर्तुं शक्यते इति केनापि ऊहितुमपि न शक्यते. केरलकलायाः प्रदर्शनं तथा दोहा नगरे स्थित्वा यत्र संस्कृतगन्धः एव नास्ति तादृशे नगरे स्थित्वा एतादृशसंस्कृतस्य अभ्यासः अत्र प्रदर्शनम् एतद् अद्भुतमासीत्. सर्वेषाम् अत्र महान्तः कवयः पण्डिताः एवं विद्वांसः अस्यां सभायाम् आसन्. ते सर्वे अत्यन्तं सन्तुष्टाः. भवताम् एतेन अत्र सामोदं वयं सर्वान् अभिनन्दामः. पुनरेकवारं करताडनं भवतु. अत्र आचार्य गोपबन्धु मिश्र महोदयम् अहं वेदिकाम् आह्वयामि. तथा श्रेयांस द्विवेदी महोदयमपि. एतौ कुलपति अत्र आगत्य अभिनन्दनं क्रियताम् इति. शान्त. गोपबन्धु मिश्र महोदयः गुजरात् विश्वविद्यालय संस्कृतविश्वविद्यालय सोमनाथ संस्कृतविश्वविद्यालयस्य कुलपतयः. श्रेयांस द्विवेदी महोदयः वाल्मीकि विश्वविद्यालयस्य कुलपतयः.
राधाकृष्णन महोदय, डायरेक्टर नाट्यधर्मी दोहा. This play was directed by Radhakrishnan sir. अत्र ससन्तोषम् एषः राधाकृष्णमहोदयः किं वदामि, सः वस्तुतः अद्य साहित्यिकसंवृत्तः, अपि तु सः नैयायिकः. न्यायशास्त्रमधीत्य कठारप्रदेशे अड्वर्टैस्मेण्ट् एजेन्सी चालयति वृत्त्या, परन्तु एतादृश कुचेष्टामपि करोति. एषा चेष्टा तस्य अभिनयचेष्टा तस्य स्वभावः. तदर्थं कालिदासविश्वविद्यालयेन तस्य अभिनयक्षेत्रे वैशारद्यम् उपलक्ष्य अभिनयभास्करः इति बिरुदेन वयं सम्मानयामः. एतत् तस्य कृते, तस्य समग्रस्य गणस्य कृते अस्माभिः प्रदत्तः सम्मानः इति अहं चिन्तयामि. इतोपि उत्तमः हर्षातिरेकात् अस्माकं कुलपतिवर्याणां कण्ठः